पाणिभ्यामपि पादाभ्यां रिङ्गन्तं नन्दमन्दिरे बालकं नन्दगोपस्य दामोदरमुपास्महे सिज्ञानमञ्जीरपदं किङ्गिनीकङ्गान्विदं कुण्डलालङ्कृतं बालं दामोदरमुपास्महे कुटिलालकसंयुक्तं गज्जालालिप्तलोसनं मयूरब्रह्म मकुटं दामोदरमुपास्महे हरन्तं नवनीतञ्जमात्रा पत्तं मुकुन्दं मोहनाकारं दामोदरम् उपास्महे इतस्ततः सञ्चरन्तं रुदन्तं च मुहुर्मुहुः रमणीयमुखाम्भोजं दामोदरमुपास्महे यक्षसा अपहरं देवं यमलार्जनपञ्जनं गोपस्त्री प्रिलालञ्जित दामोदरमुपास्महे मन्दस्मितातरं नीलं गोपीपिकृतरक्षणं कोमलानां कोमलं तं दामोदरमुपास्महे ब्रह्मरुत्रादि प्रत्येयं यशोदावत्सलं हरि भाग्यरत्नं गोकुलस्य दामोदरमुपास्महे दामोदराष्टकं पुण्यं कृष्णप्रेमप्रवर्तनं यः पठेत् श्रद्धया नित्यं पवपन्थात् विमुच्यते इति दामोदराष्टकं सम्पूर्णम्